ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकम् 18 श्लोका 8। देवेन्द्रं देवेन्द्रं मुहुः इति मुहुरिति वाजिनं हरन्तं देवेन्द्रं मुहुरिति वाजिनं हरन्तं देवेन्द्रं मुहुरिति वाजिनं हरन्तं। वह्नौ मुनिवरमण्डले जुहूषौ वह्नौ मुनिवरमण्डले जुहूषौ देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ। रुन्धाने कमलभवे क्रतोः रुन्धाने कमलभवे क्रतोः समाप्तौ रुन्धाने कमलभवे क्रतोः समाप्तौ। साक्षात् त्वं मधुरिपुम् ऐक्षथाः साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथाः स्वयं स्वम्।